नमस्कार मित्राणि शुभसन्ध्या। तो सम्प्रति वयं OSSTT 2021 संस्कृतप्रश्नपत्रस्य उत्तराणि जानीमः। ये छात्राः ऐषम संस्कृतपरीक्षां दत्तवन्तः ते इदानीं स्वस्य मूल्याङ्कनम् एतत् वीडियो दृष्ट्वा एव कर्तुम् अर्हन्ति। ततः पूर्वं भवन्तः ये केपि इदानीं पश्यन्ति कामेण्ट् बाक्स् मध्ये लिखन्तु ते कियत् अङ्कान् स्वस्य संस्कृतविषये आगमिष्यति इति चिन्तयन्ति तद्विषये। तर्हि सम्प्रति प्रारम्भं कुर्मः एव। जानीमः प्रत्येकप्रश्नस्य उत्तरं भवतां कियत् अङ्कान् शुद्धं भवति, कियत् प्रश्नानाम् उत्तराणि भवन्तः शुद्धं कृतवन्तः, कुत्रचित् संशयः अस्ति कस्मिन् विषये चर्चां कुर्मः। इतोपि एकं विषयं वक्तुम् इच्छामि। प्रातः आरभ्य CBT अर्थात् कंप्यूटर बेस्ड टेस्टिंग अर्थात् परीक्षानिमित्तमपि अस्माकं कक्षा अत्र मुक्तरूपेण प्रारम्भः भवति। प्रातःकाले संस्कृतविषयः, पुनश्च सायङ्काले अन्यविषयः अत्र पाठनं भविष्यति। अतः भवन्तः एतत् सर्वम् अत्र द्रष्टुम् अर्हन्ति। सम्पूर्णविषयद्वयं मुक्तरूपेण एव अत्र उपलब्धः भविष्यति। इतोपि वयं पूर्वमेव परीक्षार्थीनां कृते संस्कृत की नोट्स् रूपेण अपि एकस्य निर्माणं कृतवन्तः। यस्मात् सन्दर्भात् बहवः संस्कृतप्रश्नाः आसन् एव, यथा अभिस्कारपद्धतिः भवतु, पुनश्च आरोहपद्धतिविषये भवतु, क्षम्यताम् अवरोहपद्धतिः नासीत्, आरोहपद्धतिः भवतु, पद्यशिक्षणात् भवतु। अतः यदि भवन्तः कदाचित् अपि इच्छन्ति तद्विषयं, तर्हि अवश्यं भवन्तः एतत् सर्वं द्रष्टुम् अर्हन्ति। अस्तु, इदानीं प्रारम्भं कुर्मः एव। प्रथमप्रश्नः अस्ति। एते प्रश्नाः B सेट् तः अस्ति, अतः यतोहि मम स्वयं B सेट् आसीत्, अतः एते सर्वे प्रश्नाः अपि B सेट् तः एव सन्ति। प्रथमप्रश्नः आसीत् B सेट् मध्ये 41 प्रश्नः आसीत्। सामान्यश्रवणं किम् इति श्रवणकौशलात् अस्ति। ये उत्तरं जानन्ति कामेण्ट् बाक्स् मध्ये अपि लिखन्तु स्वस्य उत्तरं भवन्तः किं दत्तवन्तः इति। सामान्यश्रवणं किं? 4 विकल्पाः सन्ति। द्रुतश्रवणं, मन्दश्रवणं, वाक्यश्रवणम्, एकाग्रश्रवणं। सामान्य सिंपल रूपेण वयं किं शृणुमः? सिंपल रूपेण वयं यत् शृणुमः तद् किं भवति? तद् भवति एकाग्रश्रवणं। वयं यत् सामान्यरूपेण शृणुमः तद् भवति एकाग्रश्रवणम्। अग्रे पुनः पश्यामः। ह्रस्वस्वरस्य उच्चारणकालः, यत् ह्रस्वस्वरः अस्ति तस्य उच्चारणकालः कियत् अस्ति? ह्रस्वस्वरस्य उच्चारणकालः कियत् भवति? एकमात्रकालः, द्विमात्रकालः, त्रिमात्रकालः, चतुर्मात्राकालः। अत्र मित्र अभवत्, क्षम्यतां, चतुर्मात्राकालः इति। अत्र समीचीनम् उत्तरं जानन्ति कामेण्ट् बाक्स् मध्ये लिखन्तु भवन्तः किं लिखितवन्तः अपि परीक्षायां। ह्रस्वस्वरः भवति, स्वरवर्णस्य अपि भागत्रयं भवति। ह्रस्वस्वर, ह्रस्व, दीर्घ, प्लुतः। ह्रस्वस्वरस्य उच्चारणनिमित्तम् एकमात्रः कालः एव आवश्यकः। अनन्तरम् आ, पुनश्च क्षम्यताम्, अ, इ, उ, ऋ इमे 4 एव ह्रस्वस्वरस्य एव ह्रस्वस्वरवर्णाः वर्तन्ते। एतेषाम् उच्चारणकालः भवति एकमात्रकालः। अ, ह्रस्व, पुनः उ, ऋ इमे 4 वर्णाः सन्ति एव। अग्रिमः प्रश्नः। महाकाव्यं बद्धम्। अग्रिमः प्रश्नः अस्ति महाकाव्यं बद्धम्। महाकाव्यं बद्धं पद्य, गद्य, श्रुति, स्मृति। एतत् प्रश्न, एषः प्रश्नः ममापि अशुद्धं जातं। यदा एतस्य समुचितम् उत्तरम् अहं गृहम् आगत्य दृष्टवान्, अहं स्वयमपि बहु दुःखितः जातः। भवन्तः अपि लिखन्तु एतस्य समीचीनम् उत्तरं किम् अस्ति कामेण्ट् बाक्स् मध्ये। इदानीम् अत्रापि अहम् एतस्य उत्तरं वदामि। महाकाव्यम् इत्युक्ते किम् इति प्रारम्भिकसमये अस्माकं चिन्तनीयं। महाकाव्यं भवति महाभारतं, रामायणम्। एतत् सर्वं महाकाव्यम् इत्युक्ते सामान्यतः महाभारतमेव भवति। बहु छात्राः अत्र गद्यम् इति लिखित्वा आगतवन्तः, किन्तु अत्र समुचितम् उत्तरं भवति श्रुति इति। समुचितम् उत्तरं भवति श्रुति। अग्रिमः प्रश्नः। उदाहरणमाध्यमेन संज्ञानिरूपणं भवति। उदाहरणमाध्यमेन संज्ञानिरूपणं भवति। अवरोहप्रणाली, आरोहप्रणाली, ह्यूरिस्टिक् प्रणाली, परियोजनप्रणाली। 4 विकल्पाः सन्ति। उदाहरणमाध्यमेन अर्थात् प्रारम्भिकसमये कस्यां प्रणाल्याम् उदाहरणं भवति, अनन्तरं संज्ञातः सूत्रं प्रति गच्छति। व्याकरणपाठनसन्दर्भात् एव अयं प्रश्नः अस्ति। अवरोहः तु न भवति, यतोहि अवरोहप्रणाल्यां प्रारम्भिकसमये संज्ञा आगच्छति, अनन्तरं उदाहरणम् आगच्छति। अतः अत्र समीचीनम् उत्तरम् अस्ति आरोहप्रणाली इति। समीचीनम् उत्तरमस्ति आरोहप्रणाली।
संस्कृत कीनोट् मध्ये अपि एतस्मिन् विषये उक्तवान् एव। अग्रिमः प्रश्नः अस्ति व्याकरणशास्त्रस्य नाम अन्तरम्। अत्रापि चत्वारः विकल्पाः सन्ति। भाषाज्ञानं, ध्वनिशास्त्रं, शब्दानुशासनं, काव्यमीमांसा। व्याकरणशास्त्रस्य अपरं नाम अथवा पर्यायवाची नाम किम् अस्ति इति प्रश्नः अस्ति। अत्रापि वयं किञ्चित् अत्र मूल्याङ्कनं कर्तुं शक्नुमः। ये उत्तरं जानन्ति अपि ते अत्र समुचितम् उत्तरमपि लेखितुम् अर्हन्ति। अत्र समुचितम् उत्तरं भवति शब्दानुशासनं। व्याकरणस्य नाम भवति शब्दानुशासनम् एव। अग्रिमः प्रश्नः अस्ति 46 प्रश्नः। पठनकौशले गृहीतः मार्गः। पठनकौशले गृहीतः मार्गः कः? अर्थात् पठनकौशलाय मुख्यलक्ष्यं किम् अस्ति इति अपि चिन्तयितुं शक्नुमः। पठनकौशले गृहीतः मार्गः भावग्रहणीयता। भावग्रहणनिमित्तम् एव वयं पठनकौशलस्य पालनं कुर्मः वा पठनस्य ग्रहणं कुर्मः। अग्रिमः प्रश्नः शब्दरूपविषयः। अत्यन्तसरलः प्रश्नः एव अस्ति। गद्यक्षेत्रे, पद्यक्षेत्रे, अनुवादक्षेत्रे, व्याकरणक्षेत्रे कस्मिन् क्षेत्रे वयं शब्दरूपविषयं पठामः? यद् वयं संस्कृतसाहित्ये शब्दं पठामः तत् शब्दरूपः कुत्र आगच्छति? शब्द अर्थात् रामः शब्दः, श्यामः शब्दः इत्यादि शब्दाः। अत्यन्तसरलः प्रश्नः अस्ति। व्याकरणभागे एव किम् एतद् उत्तरं भवति। शब्दरूपं वयं कुत्र पठामः? व्याकरणक्षेत्रे पठामः। अग्रिमः प्रश्नः अस्ति लिपयः ते स्मृता। ये अस्माकं लिपयः सन्ति ते लिपयः कति विधाः इति प्रश्नः अस्ति। लिपयः पञ्चधा लिपयः सन्ति एव। अग्रिमः कीदृशी विद्या न भवति। बहुवारमपि विगते वर्षे अपि एषः प्रश्नः आसीत्। कीदृशी विद्या न भवति? पुस्तकार्था विद्या, लुप्ता विद्या, विस्मृता विद्या, अप्रयुक्ता विद्या। उत्तरं ये जानन्ति कामेण्ट् बाक्स् मध्ये अपि लेखितुम् अर्हन्ति। एतस्य समीचीनम् उत्तरमस्ति पुस्तकास्था विद्या न भवति इति। अग्रिमः प्रश्नः प्रत्यक्षपद्धते कति सोपानानि सन्ति? एतस्य उत्तरं ये सम्यक्तया अस्माकं संस्कृत कीनोट् दृष्टवन्तः ते जानन्ति एव। यतोहि तत्र विस्तृतरूपेण प्रत्यक्षपद्धत्या कति सोपानानि सन्ति ते च के इत्यादि विषयम् उक्तवान् एव। अतः प्रत्यक्षपद्धते 5 सोपानानि सन्ति। अग्रिमः प्रश्नः अस्ति माहेश्वरस्य सूत्राणि कति? अत्यन्तसरलः प्रश्नः। ये केपि संस्कृतछात्राः सन्ति ते जानन्ति एव। 11, 12, 13, 14 ये जानन्ति कामेण्ट् बाक्स् मध्ये लिखन्तु एव। ये न जानन्ति स्वस्य मूल्याङ्कनमपि कर्तुम् अर्हन्ति। 14 माहेश्वरसूत्राणि इति एव व्याकरणे सन्ति। उच्चारितरूपा वाणी परा पश्यन्ति मध्यमा वैखरी। संस्कृत कीनोट् मध्ये उक्तवान् एव वाणी चतुर्विधा परा पश्यन्ति वैखरी मध्यमा। अत्र प्रश्नः अस्ति उच्चारितरूपा या वाणी उच्चारिता भवति तदा सा वाणी तस्य वाण्याः कीदृशी रूपा अस्ति? समुचितम् उत्तरम् अस्ति वैखरी वाणी। वैखरी भवति उच्चारिता वाणी। छद्मव्याकरणं भवति। विगतवर्षे 2016 वर्षे आसीत्, 2019 वर्षे अपि आसीत् अयं प्रश्नः। छद्मव्याकरणं भवति प्रक्रियाव्याकरणं, सूत्रात्मकं, व्याख्यात्मकं, व्यावहारिकं। ये उत्तरं जानन्ति लेखितुम् अत्रापि अर्हन्ति। छद्मव्याकरणं भवति व्यावहारिकं व्याकरणं। संस्कृतशिक्षणस्य लक्ष्यं भवति। संस्कृतपाठनस्य मुख्यं लक्ष्यं किम् अस्ति? संस्कृतशिक्षणस्य मुख्यं लक्ष्यं भवति ज्ञानात्मकः एव। यदा संस्कृत कीनोट् मध्ये एतदपि अहम् उक्तवान् एव। प्रथमे एव अस्ति संस्कृतशिक्षणस्य मुख्यं लक्ष्यम् अस्ति ज्ञानात्मकः एव। वयं संस्कृतं ज्ञानाय एव पाठयामः, न तु अर्थोपार्जनाय, कर्मनियुक्तिनिमित्तं, न तु धर्मोपार्जनाय। अस्माकं संस्कृतपाठनस्य मुख्यं लक्ष्यम् अस्ति ज्ञानोपार्जनं। प्रत्येकविषयस्य प्रत्येकभाषायाः मुख्यलक्ष्यं ज्ञानोपार्जनं। कस्य उच्चारणप्रयत्नः, क वर्णस्य उच्चारणप्रयत्नः कियत् अस्ति? कस्य उच्चारणप्रयत्नः स्पष्टः भवति। अग्रिमः परोक्षपद्धतिः बाहुल्येन प्रयुज्यते। परोक्षपद्धत्याः प्रयोगः कस्मिन् क्षेत्रे भवति? गद्ये, पद्ये, व्याकरणे, अनुवादे। समुचित उत्तरं ये जानन्ति कामेण्ट् बाक्स् मध्ये अपि लेखितुम् अर्हन्ति। परोक्षपद्धतिः बाहुल्येन गृह्यते पद्यभागे। यत् अस्माकं प्राचीनपरम्परायां पद्यभागे एतस्य प्रयोगः अधिकाधिकः भवति स्म। अग्रिमः प्रश्नः अल्पाक्षरं किं भवति? सूत्रं,
भाष्यं विवरणं वृत्तिः अल्प अक्षरं व्याकरणसन्दर्भात् एव अस्ति। अल्प अक्षरस्य व्यवहारः कुत्र भवति? अल्प अक्षर सूत्रे एव भवति। यतोहि भाष्यं भवति विशालकायं, कस्यचित् विषये अपि यदि वदामः चेत् विवरणं भवति तदपि अधिकं भवति, वृत्तिः अपि अधिकं भवति। अतः अल्पाक्षरं भवति सूत्रम्। इकयोणोचि एतस्य यदि एतत् सूत्रमस्ति, एतस्य व्याख्या बहु दीर्घं भवति। अतः सम्यक् उत्तरं 57 इत्यस्य भवति सूत्रम्। अग्रिमः प्रश्नः अस्ति पद्धतेः नामान्तरम्। आरोहपद्धति अपरः नामः। उच्चारणपद्धति, पठनपद्धति, श्रवणपद्धति, आविष्कारपद्धति। समीचीनम् उत्तरम् अत्र अस्ति आरोहपद्धत्याः अपरनाम अस्ति आविष्कारपद्धति। अत्यन्तं बहु महत्त्वपूर्णः प्रश्नः आसीत्। अहं बहुवारम् एतस्मिन् विषये अपि उक्तवान्, पाठितवान्। अग्रिमं प्रश्नं प्रति गच्छामः। पदच्छेदः क्रियते। पदच्छेदः कस्मिन् क्षेत्रे भवति? पदच्छेदः क्रियते व्याख्याने। सूत्रे तु न भवति, यतोहि सूत्रं स्वयमेव स्वतन्त्रं भवति। पदच्छेदः कुत्र भवति? पद्यशिक्षणे भवति। तदा पुनः कदा भवति? यदा व्याख्यानं कुर्मः तदा एव पदच्छेदः भवति। इतोपि अत्र एकः प्रश्नम् अहं प्रायः त्यक्तवान् इति चिन्तयामि। समस्तपदस्य अवबोधनिमित्तं वाक्यं किम् इति 59 तमप्रश्ने एव अस्ति। समस्तपद अवबोधनिमित्तं वाक्यं विग्रहवाक्य समासे भवति समस्तपद, तस्य अर्थज्ञानाय वयं किं व्यवहारं कुर्मः? विग्रहवाक्यं। यदि येषां सविधे अस्ति ते द्रष्टुम् अर्हन्ति। विग्रहवाक्यम् इति एतस्य समुचितम् उत्तरं भवति। अस्तु, अग्रिमं प्रश्नं प्रति गच्छामः। श्लोके सामान्यतः पादानां संख्या कियत्? यत् सुभाषितम् अथवा श्लोकं भवति तत्र पादानां संख्या सामान्यतः कियत् भवति? 5, 3, 4, 6। जानन्ति उत्तरं कामेण्ट् बाक्स् मध्ये लिखन्तु। श्लोके सामान्यतः पादानां संख्या भवति 4। अत्र श्लोके भवति 4 पादाः एव श्लोकेषु भवन्ति एव। अग्रिमः प्रश्नः। अक्षरस्य अनुकरणे या लिखनं भवति, अक्षरस्य अनुकरणं कृत्वा वयं यद् लिखामः तद् किं भवति? प्रतिलेखविधि, अनुलेखविधि, श्रुतलेख, रचनालेख। लेखनसन्दर्भे अपि उक्तवान् अहम्। अत्रापि प्रतिलेखः, अनुलेखः, श्रुतलेखः एवं प्रकारेण लेखानिमित्तं 3 विधयः सन्ति। रचनालेखं तु न भवति एव लेखनकौशलस्य उपायेषु। अतः यदा अक्षरम् अनुकरणं कृत्वा यदा वयं लिखामः तदा का पद्धतिः भवति? यदा वयम् अक्षरम् अनुकरणं कृत्वा लिखामः तदा भवति अनुलेखविधिः। अग्रिमः प्रश्नं प्रति गच्छामः। ये उत्तरं जानन्ति कामेण्ट् बाक्स् मध्ये अपि लिखितुम् अर्हन्ति। स्वरेण यत् पाठ्यते तत् किम्? यद् वयं पठामः, सस्वरं पठामः तद् किं भवति? सस्वरपठनं, मन्दपठनं, द्रुतपठनं। 4 विकल्पाः सन्ति एव। मन्द्रपठनं, मन्दपठनं एवं प्रकारे विकल्पद्वयम् अत्र अस्ति। सस्वरं वयं किं पठामः? प्रारम्भिकसमये जानीमः, सस्वरं तु वयं पद्यमेव पठामः। स्वरेण वयं यत् पठामः तद्भवति सस्वरपठनम्। अग्रिमः प्रश्नः अस्ति उच्चैपाठः करणीयः, निषिद्धः, प्रशस्तः, शोभनीयः। यदि वयं किमपि विषयम् उच्चैः पठामः तद् उचितं वा अनुचितम् इति सः पृच्छति। करणीयं चेत् उचितः भवति, निषिद्धः अत्र प्रशस्तः उत्तमसन्दर्भः भवति, शोभनीयः अपि करणीयसन्दर्भः भवति। अतः अत्र समीचीनम् उत्तरं किम् अस्ति? अत्र समीचीनम् उत्तरं भवति निषिद्धः इति। यतोहि उच्चाङ्गे पठनाय एव सर्वदा बहिष्कारः भवति। यतोहि यः कश्चन यदि उच्चैः पठति चेत् सः अधिककालपर्यन्तं पठितुं न अर्हति। अतः उच्चैः पाठः निषिद्धः भवति। अग्रिमं प्रश्नं। मुखं भाषणं डेस् प्रमाणं। मुखं भाषणं डेस् प्रमाणं? विद्या, ध्वनि, शब्द, अर्थ। एतद् चाणक्यस्य एकस्मात् श्लोकात् एव अयं प्रश्नः अस्ति। मुखभाषणं डेस् प्रमाणं? मुखभाषणं शब्दप्रमाणं। यदि कश्चन मुखेन वदति तर्हि सः विषयं जानाति इति वयं ज्ञातुं पारयामः। मुखभाषणं शब्दप्रमाणं। नाट्य अभिनयेन डेस् दक्षतायाः शिक्षणं भवति? नाट्य अभिनयं कृत्वा वयं किं पाठयामः? अभिनयं कृत्वा वयं कस्य दक्षतायाः विकासं कुर्मः? पठनं, भाषणं, श्रवणं, लेखनम्। अत्र समीचीनम् उत्तरं भवति पठनं। वयं नाटकम् अभिनयं कृत्वा सामान्यरूपेण पाठयितुं समर्थाः। अग्रिमः प्रश्नः। शीघ्रातिशीघ्रपठनं
अबघोषपठनं क्षम्यताम् अबघोषपठनं यन्त्रवत् पठनम् आक्षरिकपठनं लघ लययुक्तपठनं शीघ्रातिशीघ्रं यदि वयं पठामः तत् पठनं कस्य पठनस्य अन्तर्भुक्तं भवति? शीघ्रातिशीघ्रं पठनं भवति यन्त्रवत् पठनस्य एव अन्तर्भुक्तं भवति। यदि कश्चन शीघ्रातिशीघ्रं पठति तर्हि सः यन्त्रवत् एव पठति। अग्रिमः प्रश्नः अस्ति खण्डान्वयपद्धतितः अस्ति, अन्वयपद्धतितः एव वर्तते। खण्डान्वयः प्रयुज्यते गद्ये पद्ये व्याकरणे अनुवादे। खण्डान्वयः कुत्र भवति एव, यतोहि अन्वयपद्धतिः पद्यशिक्षणे चलति, अतः खण्डान्वयपद्धतिः अपि पद्यशिक्षणे एव भवति। लिखनप्रणाली विशेषतः दृश्यते व्यवहारेषु श्रवणाभ्यासे पठनाभ्यासे उच्चारणदोषे। लिखनप्रणाली विशेषतः दृश्यते पठन हरि ओं श्रवणकौशलप्रक्रियायाः अङ्गः भवति चयनात्मकश्रवणं। क्षम्यताम्, अत्र चयनात्मकश्रवणस्य एव अङ्गः भवति श्रवणकौशलस्य अङ्गः। अग्रिमः प्रश्नः अस्ति चतुर्नपुंसकलिङ्गे प्रथमा विभक्ति। चतुर्शब्दस्य नपुंसकलिङ्गे प्रथमविभक्त्यां किं भवति? चत्वारि इति भवति। यतोहि चत्वारः पुल्लिङ्गे चतस्रः स्त्रीलिङ्गे भवति। चतुर्णां षष्टिविभक्त्यां भवति। यत् शब्द षष्टि बहुवचने किं भवति? यया याभ्यां यासां यस्याम्। अत्र समुचितम् उत्तरं भवति क्षम्यतां यया याभ्यां यासां पुनश्च यस्याम्। अतः समुचितम् उत्तरं भवति यासां। क्रियान्वयी किं? क्रियान्वयी किं? समासः वाक्यं पदं क्षम्यतां समासः वाक्यं पदं कारकम्। अत्र भवति क्रियान्वयी कारकं। कारकस्य अर्थमेव एवम् आगच्छति क्रियान्वयी कारकं। क्रियायाः अधीनस्थ एव भवति कारकं, समुचिततरं भवति कारकम्। अग्रिमः प्रश्नः 74 पतिशब्दस्य तृतीय एकवचने किम्? अत्यन्तसरलः प्रश्नः। उत्तरं ये जानन्ति कामेण्ट् बाक्स् मध्ये लिखन्तु। पत्याः पतिना पतेः पत्युः इति। पतिशब्दस्य तृतीय एकवचने किं भवति? समुचित उत्तरं भवति पत्या इति। अग्रिमः प्रश्नः आगमि लिट् प्रथमपुरुष एकवचने। अत्यन्तसरलः प्रश्नः एव, धातुप्रकरणात् एव अस्ति। उत्तरं ये जानन्ति लिखन्तु। अत्यन्तसरलः प्रश्नः आगमिष्यति। पाचके शब्दस्य स्त्रीप्रत्ययरूपं भवति। स्त्रीप्रत्ययसन्दर्भात् एव अस्ति। पाचकाः पाचकं पाचिका पाचिकाः। पाचिकाः बहुवचनरूपं, पाचकः पाचकस्य बहुवचनरूपं, पाचकं पाचकस्य द्विवचनरूपम्। अतः अत्र समुचितम् उत्तरं भवति पाचिका इति। अग्रिमः प्रश्नं प्रति गच्छामः। राम प्लस् इन् शुद्धनिष्पन्नं रूपं। राम प्लस् इन् पदयोः संयोगे कः रूपः भवति? राम प्लस् इन् इति शब्दयोः संयोगे रामेण इति शब्दः निष्पन्नः भवति। अग्रिमं प्रश्नं प्रति गच्छामः। दधि प्लस् आयन् सन्धिनिष्पन्नरूपं किम्? इकयोणोचि इति सूत्रस्य अत्र पालनं भवति। इको युक्त यणचि, यतोहि अन्ते इ अस्ति, अनन्तरं यण् अस्ति। क्षम्यताम् एकं क्षणम्। इकयोणचि इति सूत्रस्य अत्र पालनं भवति। यदि कदाचित् सन्धि प्रथम इ आगच्छति अनन्तरं यदि स्वरवर्णः आगच्छति तदा इ इत्यस्य स्थाने य इत्यस्य आदेशः भवति। दधि प्लस् आयान दध्यायन इति अत्र शुद्धं रूपं भवति। अतः विकल्पद्वितीयः अत्र समुचितं भवति। अग्रिमः प्रश्नः परियुक्तकारः शुद्धनिष्पन्नरूपं किम्? परियुक्तकार शुद्धनिष्पन्नरूपं किम्? परिष्कार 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 परिष्कार। अत्र शुद्धं रूपं भवति परियुक्तकार परिष्कारः। व्याकरणसन्दर्भात् ये प्रश्नाः सन्ति अत्यन्तसरलाः प्रश्नाः सन्ति। पठयुक्त शत्रु किं? पठत् पठमान क्षम्यतां पठत् पठमानः पठनं पठितवान्। अधः गच्छामि। पठितवान् तवतु प्रत्यय त इति लिखामि। पठनं ल्यूट् प्रत्यय। अग्रे अस्ति पठमानः सानस् प्रत्यय। अन्ते अस्ति पठत्। पठ धातुः शत्रुप्रत्ययस्य संयोगे पठत् इति तस्य मूलरूपं भवति। अनन्तरं तत्र पुनः पुल्लिङ्गे पठन्, स्त्रीलिङ्गे पठन्ति दीर्घिकार एव आगच्छति। अतः अत्र समुचितम् उत्तरमस्ति पठत् इति। भवन्तः अपि मूल्याङ्कनं कर्तुमपि अर्हन्ति कः कियत् अङ्कान् आनयति। इदानीम् अयं प्रश्नः अस्ति अनुच्छेदसन्दर्भात्। अनुच्छेदम् अत्र न उपस्थापितवान्। भवन्तः स्वयम् अनुच्छेदं दृष्ट्वा अपि एतस्य मूल्याङ्कनं कर्तुम् अर्हन्ति। प्रथमः प्रश्नः सत्वं
अस्य प्रासंगिक अर्थः कः? अनुच्छेदानुगुणं सत्वम् इति शब्दस्य कः अर्थः? सत्वम् इति शब्दस्य अर्थः अस्ति जन्तुः इति। क्षम्यतां, सत्वम् इति शब्दस्य अर्थः अस्ति जन्तुः। सिंहैः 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 पश्यन्तु, अस्य मूलरूपं पश्यन्तु। सिंहे भवति सिंही इति शब्द एतस्य मूलरूपं भवति। अतः एतस्य कारकं किम् इति अत्र पृच्छति। कथनार्थे चतुर्थी तु नास्ति, सम्प्रदाने तदर्थे तुम् लोपे। अतः अत्र समुचितम् उत्तरं भवति सम्प्रदाने चतुर्थी। शृगालशिशुः समासः कः? बहुव्रीहि, क्षम्यतां, बहुव्रीहि कर्मधारय तत्पुरुषः दिगु। उत्तरं ये जानन्ति कमेण्ट् बाक्स् मध्ये लिखन्तु। अत्र समुचितम् उत्तरं भवति तत्पुरुषसमासः। शृगालस्य शिशुः शृगालशिशुः एवं भवति। सन्धिसन्दर्भात् एव अस्ति। कस्मिंश्चित् सन्धिविच्छेदं कुरुतु। कस्मिन् जुक्तचित्, कस्मात् जुक्तचित्, कः जुक्तचित्, कयोः जुक्तचित्। उत्तरं वदामि एकस्य एकस्य। अधो गच्छामि। कयोः जुक्तचित्, कयोश्चित्, कः जुक्तचित्, कश्चित्, कस्मात् जुक्तचित्, कस्माच्चित्, कस्मिन् जुक्तचित्, कस्मिंश्चित्। अतः अत्र समुचितम् उत्तरं भवति, क्षम्यतां, कस्मिन् जुक्तचित्, कस्मिंश्चित्। तेन तेन सन्दर्भात् एव अस्ति, अनुच्छेदसन्दर्भात् एव। तेन इत्यस्य कारकं किम्? करणे तृतीया, हेतु तृतीया, अनुक्तकर्तरि तृतीया, अंगविकारे तृतीया। बहुजनाः एतस्य करणे तृतीया इति स्थापितवन्तः, किन्तु एतस्य शुद्धम् उत्तरं भवति, क्षम्यताम्, अनुक्ते कर्तरि तृतीया। शुद्धम् उत्तरमस्ति अनुक्ते कर्तरि तृतीया। अग्रिमं प्रश्नं प्रति गच्छामः। राजेव राजेव एतस्य सन्धिविच्छेदं किं भवति? अयं प्रश्नः पद्यसन्दर्भात् एव अस्ति। राजेव, राजाजुक्त इव राजेव। सारङ्गेण अस्य प्रासङ्गिकम् अर्थं किम्? सारङ्गेण इति पदस्य प्रकृतम् अर्थं किं भवति? प्रासङ्गिक अर्थं भ्रमरेण, चातकेन, पक्षिणा, हरिणे। एतस्य हरिणेन, क्षम्यतां, हरिणेन इति भवति। एतस्य समुचित उत्तरं भवति हरिणेन। पद्यसन्दर्भात् एव अस्ति। एतस्य समुचितम् उत्तरम् अस्ति हरिणेन इति। अग्रिमः प्रश्नः। घृतः, घृत इति शब्दस्य अत्र कः अर्थः भवति? का विभक्ति भवति? कारकं किं? कर्तरि प्रथमा, उक्ते कर्मणि प्रथमा, संबोधने प्रथमा, अव्ययपदयोगे प्रथमा। उत्तरं ये जानन्ति लिखितुम् अर्हन्ति एव। हृतः इत्यस्य समीचीनम् उत्तरं भवति उक्ते कर्मणि प्रथमा इति। अग्रिमं प्रश्नं प्रति गच्छामः। अतिर्हंसा विषयः अस्ति। अतिर्हंसा समासं किं? कर्मधारय तत्पुरुषः बहुव्रीहि अव्ययीभाव। अत्र समुचितम् उत्तरं भवति बहुव्रीहि समास इति। अग्रिमः प्रश्नः अस्ति। भ्रमतः प्रकृतिप्रत्ययं च निरूपयत वा दर्शयत। भ्रमयुक्तशत्रु, भ्रमयुक्तत, भ्रमयुक्ततवतु, भ्रमयुक्तत्वा। भ्रमयुक्त अधः गच्छामि। एकस्य एकस्य एव उदाहरणम् अत्र वदामि। भ्रमयुक्तत्वा, भ्रमित्वा। तथैव भ्रमयुक्ततवतु, भ्रमितवान् वा भ्रमितवती वा भ्रमितवत् एवं प्रकारेण भवति। भ्रमयुक्तता भ्रमतः भवति। अत्र अस्ति भ्रमयुक्तता भ्रमतः, भ्रमतः भ्रमिता एवं प्रकारेण भवति। पुनः अस्ति भ्रमयुक्तशत्रु, भ्रमत्, भ्रमन्, भ्रमन्ति। अतः समीचीनम् उत्तरं भ्रमत् इति भवति। अग्रिमः प्रश्नः। वैराग्यशतकस्य कविः कः? एते प्रश्नाः अहं संस्कृतकवीनां योगदानम् इति सन्दर्भेण एकं वीडियों कृतवान्। तस्मात् सन्दर्भात् सर्वे प्रश्नाः सन्ति एव। वैराग्यशतकस्य कविः कः? भवभूति श्रीहर्ष भर्तृहरिमाघः। वैराग्यशतकस्य कर्ता भवन्ति भर्तृहरि। भर्तृहरेः शतकत्रयं प्रसिद्धं वर्तते। चण्डीशतकं, वैरागशतकं, पुनश्च शृङ्गारशतकम्। इतोपि तस्य वाक्यपद्यस्य रचनाकारः अपि भर्तृहरिः वर्तते। अग्रिमः प्रश्नः। बाणभट्टस्य कादम्बरी एका का भवति? बाणभट्टस्य कादम्बरी एका का भवति? कथा, चम्पू, विरुद्धम्, आख्यायिका। भट्टस्य कादम्बरी एका कथा अस्ति। कालिदासस्य महाकाव्यसङ्ख्या कियत्? 2, 3, 4, 5। उत्तरं ये जानन्ति ते लिखितुम् अर्हन्ति कमेण्ट् बाक्स् मध्ये। कालिदासस्य महाकाव्यसङ्ख्या 2। अग्रिमः प्रश्नः। भ्रासस्य कृतयः कति सन्ति?
10 11 12 13 प्रश्नः साक्षात् एव यत् संस्कृत कीनोट् इति निर्मितवान् तस्मात् सन्दर्भात् बहवः प्रश्नाः सन्ति एव। भासस्य कृतयः 13 वर्तन्ते। मालतीमाधवं कृतिः, मालतीमाधवं कस्य कृतिः इति प्रश्नः अस्ति। कालिदासः, क्षम्यतां, कालिदासः, भासस्य, भवभूतेः, श्रीहस्तस्य। मालतीमाधवं कस्य कृतिः भवति? मालतीमाधवस्य रचयिता कः? मालतीमाधवः कृतिः भवति भवभूतेः। अग्रिमः प्रश्नः, नैषधकाव्यस्य कथावस्तुना कस्य आधारितः भवति? रामायणं, महाभारतं, विष्णुपुराणं, भागवतम्, अनन्तरम् एवं प्रकारेण 4 विकल्पाः सन्ति। उत्तरं ये आनन्ति लेखितुम् अर्हन्ति अत्र कमेण्ट् बाक्स् मध्ये। नैषधकाव्यस्य कथावस्तुनः आधारितं भवन्ति महाभारतस्य। महाभारत आधारित एव नैषधस्य एव रचनां भवति। अग्रिमः प्रश्नः, नळचम्पू कस्य कृति वर्तते? खेमेन्द्र, भोजदेवः, त्रिविक्रम, बाणभट्टः। नळचम्पू कस्य कृति अस्ति? उत्तरं ये आनन्ति लेखितुम् अर्हन्ति। नळचम्पू भवति त्रिविक्रमभट्टस्य कृति। गीतागोविन्दस्य प्रणेता कः? बहुवारं परीक्षासु आसीत्, अभ्यासं बहुवारम् अहं कारितवान्। अत्र सम्यक् उत्तरं भवति जयदेवः इति। संशयः नास्ति, बहु सरलः प्रश्नः। दण्डिनः प्रबन्धः, दण्डिनः 3 प्रबन्धाः एव प्रसिद्धाः सन्ति। अग्रिमः प्रश्नः, शकुन्तलायाः जननी का? उर्वशी, रम्भा, मेनका, चित्रउङ्गा। प्रश्नः कालिदासस्य जीवनी सन्दर्भात् एव अस्ति। शकुन्तलायाः जननी मेनका। चिन्तयामि भवन्तः सर्वे एतस्य प्रश्नपत्रस्य मूल्यांकनं कृतवन्तः, ज्ञातवन्तः भवन्तः कियत् अङ्कानि प्राप्तवन्तः इति। अस्तु भवन्तः, वयं पुनः मिलामः अग्रिमविषये अग्रिमसत्रे। भवन्तः कियत् अङ्कान् प्राप्तवन्तः कमेण्ट् बाक्स् मध्ये अपि लिखन्तु। पुनः मिलामः प्रतिदिनं सायङ्काले, प्रातःकाले च CPT निमित्तं पठामः। तावत्पर्यन्तं विरमामि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरं। धन्यवादः।